वेदशास्त्रागमादीनां आयुरारोग्यमेधानां समाहितमनसश्चास्तु पुण्याहं सर्वशुद्धिकृत् शङ्खचक्रगदा पद्मयुक्तः प्रीयतां वासुदेवोऽयं श्रीपतिः सर्वसिद्धिदः प्रीयतां प्रीयतामध्य पूर्वोत्तर सर्वदेवताः इत्थमेकायन प्रोक्तं पुण्याहं दीक्षितोत्तमैः वाचयित्वा तदिद्भिः समात्मानं प्रोक्षयेत् पुरः इति वाचयित्वा कल्याणमहोत्सवाराधनकर्मणः पुण्याहं भवन्तो ब्रुवन्तु। पुण्याहं कर्मणोऽस्तु पुण्याहं कर्मणोऽस्तु पुण्याहं कर्मणोऽस्तु। ॐ यत्पुण्यं नक्षत्रं तत्फट्कुरुदेतोपव्यशं यथा वै सूर्य उदयते नक्षत्रं नैति यावद्यत्र सूर्यो गच्छेत् यत्र त्रयं पश्येत् तावति कुर्वे यत्कार्येष्य पुण्याः एव कुरुते। ॐ कर्णः स्वस्ति भवन्तो ब्रुवन्तु। कर्मणे स्वस्ते कर्मणे स्वस्ते कर्मणे स्वस्ति। इन्द्रो वृद्धस्रवाः हसिनः पूषा विश्ववेदाः हस्ताक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु। ॐ कर्मणः वृद्धिं भवन्तो ब्रुवन्तु। कर्मरुध्यतां कर्मरुध्यतां कर्मरुध्यतां। स्महव्यैर्नमसोपसद्य मित्रं देवं मित्रधेयं नो वस्तु हविषा वर्धयन्तः सञ्जीवेम सवीराः। ॐ भुवः ॐ सुवः ॐ तत्संयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये स्वस्तिरस्तु नः। मानुषेभ्यः ऊर्ध्वं जगादुभेषजो शन्नो अस्तु द्विपदे शन्तचतुष्पदे। ॐ शान्तिः शान्तिः शान्तिः। ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। साधकहस्तात् दर्भान् गृहीत्वा तान् करकोपरिविन्यस्य साक्षितमर्घ्यपात्रं करकवामपार्श्वे विन्यस्य करकजलम् अर्घ्यजले सिञ्चन्। ॐ अधशान्तिरस्तु तुष्टिरस्तु पुष्टिरस्तु वृद्धिरस्तु अविघ्नमस्तु आयुष्यमस्तु आरोग्यमस्तु धनधान्य समृद्धिरस्तु ऐशान्यां बहिर्देशे अनिष्टनिरसनमस्तु आग्नेयां यत्पापं तत्पतितमस्तु सर्वसम्पदस्तु सर्वशोभनमस्तु। अथ अर्घ्यजलं करकोदकेन संयोज्य घटिमेళం। ॐ शतधारकं सहस्रधारमपरिमितधारमच्चिन्द्रमनन्तमक्षय्यं परमं पवित्रं भगवान् वासुदेवः स्थानानि देशानि सहस्रबाहुः वरेण्यनाम विरजांसि नाम तेभ्यो नमस्ते मधुसूदनाय तत्राभिमानं परिरक्षयन्तम्। ॐ प्राच्यादिशि वासुदेवो मा एतात् ॐ दक्षिणायां सङ्कर्षणो मा भेतात् प्रतीच्यां प्रद्युम्नो मा जेतात् ॐ उदीच्यां दिशि अनिरुद्धो मा जेतात् ॐ ऊर्ध्वायां दिशि गदाधरो महापुरुषो मा जेतात्। येभ्यः श्रीवैष्णवेभ्यः नानागोत्रेभ्यः नानानामभ्यः वासुदेव पुण्याहवाचन मन्त्रजप दक्षिणां यजमानस्य मनसोत्साह अपरिमित हिरण्यं तुभ्यमहं सम्प्रददे नमः। पुण्याह जलेन कल्याण महोत्सवोपकरणानि सर्वत्र प्रोक्षयेत्। शुचिवो हव्यामृत शुचीनागं शुचिगुं हिनाम्यध्वरगुं शुचिभ्यः हृदेन सत्यं वृथापायं शुचिजन्मानशुचेः पावकाः अग्निशुचिः व्रततमशुचिर्विप्रशुचिः शुचिरोचनाहुतः उदग्ने शुचेस्तव शुक्राभ्राजन्तैरते तव ज्योतिविश्वक्षयः हेतोर्विन्द्रं तव आमशुद्धं शुद्धेन साम्नः शुद्धैरुक्तैर्वा वृद्ध्वांसं शुद्ध आशीर्वा ममत् इन्द्रः शुद्धो न आदहि शुद्धः शुद्धाभिवृद्धिभिः शुद्धो रयिं निधारय शुद्धो मध्यस्थोम्यः इन्द्रः शुद्धो हिनो रयिं शुद्धो रत्नानि दासुषे शुद्धो वृत्राणि जिघ्नसे शुद्धो वाचं शिशाससि ब्राह्मणेषु मृतकं हितं येन देवा पवित्रेण आत्मानं पुरते सदा तेन सहस्रधारेण पापमान्यं पुनन्तु मा प्राजापत्यं पवित्रं श्रितोऽध्यामकं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म मुनीमहे इन्द्रसुनीते सामा पुनातो सोमस्वस्यावरुणः समीच्या यमो राजा पुनाभिः पुनातु मा। जात।